श्रीशनैश्चर्यस्तोत्रम्। ततः कृताञ्जलिर्भूत्वा स्तुतिं चक्रे स्वबालकः भयेन महता युक्तस्तः समप्रयच्छ तं मुनिं। पिप्पलादो द्विजश्रेष्ठः पणिपत्ये मुहुर्मुहुः नमस्ते क्रोधसंस्थाय पिङ्गलाय नमोऽस्तुते। नमस्ते वसुरूपाय कृष्णाय च नमोऽस्तुते। नमस्ते रौद्रदेहाय नमस्ते चान्तकाय च। नमस्ते यमसंज्ञाय नमस्ते सौरये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तुते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। ततः कृताञ्जलिर्भूत्वा स्तुतिं चक्रे स्वबालकः भयेन महता युक्तस्तः समप्रयच्छ तं मुनिं। पिप्पलादो द्विजश्रेष्ठः पणिपत्ये मुहुर्मुहुः नमस्ते क्रोधसंस्थाय पिङ्गलाय नमोऽस्तुते। नमस्ते वसुरूपाय कृष्णाय च नमोऽस्तुते। नमस्ते रौद्रदेहाय नमस्ते चान्तकाय च। नमस्ते यमसंज्ञाय नमस्ते सौरये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तुते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। ततः कृताञ्जलिर्भूत्वा स्तुतिं चक्रे स्वबालकः भयेन महता युक्तस्तः समप्रयच्छ तं मुनिं। पिप्पलादो द्विजश्रेष्ठः पणिपत्ये मुहुर्मुहुः नमस्ते क्रोधसंस्थाय पिङ्गलाय नमोऽस्तुते। नमस्ते वसुरूपाय कृष्णाय च नमोऽस्तुते। नमस्ते रौद्रदेहाय नमस्ते चान्तकाय च। नमस्ते यमसंज्ञाय नमस्ते सौरये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तुते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। ततः कृताञ्जलिर्भूत्वा स्तुतिं चक्रे स्वबालकः भयेन महता युक्तस्तः समप्रयच्छ तं मुनिं। पिप्पलादो द्विजश्रेष्ठः पणिपत्ये मुहुर्मुहुः नमस्ते क्रोधसंस्थाय पिङ्गलाय नमोऽस्तुते। नमस्ते वसुरूपाय कृष्णाय च नमोऽस्तुते। नमस्ते रौद्रदेहाय नमस्ते चान्तकाय च। नमस्ते यमसंज्ञाय नमस्ते सौरये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तुते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। ततः कृताञ्जलिर्भूत्वा स्तुतिं चक्रे स्वबालकः भयेन महता युक्तस्तः समप्रयच्छ तं मुनिं। पिप्पलादो द्विजश्रेष्ठः पणिपत्ये मुहुर्मुहुः नमस्ते क्रोधसंस्थाय पिङ्गलाय नमोऽस्तुते। नमस्ते वसुरूपाय कृष्णाय च नमोऽस्तुते। नमस्ते रौद्रदेहाय नमस्ते चान्तकाय च। नमस्ते यमसंज्ञाय नमस्ते सौरये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तुते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। ततः कृताञ्जलिर्भूत्वा स्तुतिं चक्रे स्वबालकः भयेन महता युक्तस्तः समप्रयच्छ तं मुनिं। पिप्पलादो द्विजश्रेष्ठः पणिपत्ये मुहुर्मुहुः नमस्ते क्रोधसंस्थाय पिङ्गलाय नमोऽस्तुते। नमस्ते वसुरूपाय कृष्णाय च नमोऽस्तुते। नमस्ते रौद्रदेहाय नमस्ते चान्तकाय च। नमस्ते यमसंज्ञाय नमस्ते सौरये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तुते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। ततः कृताञ्जलिर्भूत्वा स्तुतिं चक्रे स्वबालकः भयेन महता युक्तस्तः समप्रयच्छ तं मुनिं। पिप्पलादो द्विजश्रेष्ठः पणिपत्ये मुहुर्मुहुः नमस्ते क्रोधसंस्थाय पिङ्गलाय नमोऽस्तुते। नमस्ते वसुरूपाय कृष्णाय च नमोऽस्तुते। नमस्ते रौद्रदेहाय नमस्ते चान्तकाय च।
नमस्ते यमसंज्ञाय नमस्ते सरए विभो नमस्ते मन्दसंज्ञाय शनैश्चरणमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। ततः कृताञ्जलिर्भूत्वा स्तुतिं चक्रे स्वबालकः भयेन महता युक्तस्तः समप्रयच्छ तं मुनिं। पिप्पलादो द्विजश्रेष्ठः पणिपत्ये मुहुर्मुहुः नमस्ते क्रोधसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते वसुरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते चान्तकाय च नमस्ते यमसंज्ञाय नमस्ते सरए विभो नमस्ते मन्दसंज्ञाय शनैश्चरणमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। ततः कृताञ्जलिर्भूत्वा स्तुतिं चक्रे स्वबालकः भयेन महता युक्तस्तः समप्रयच्छ तं मुनिं। पिप्पलादो द्विजश्रेष्ठः पणिपत्ये मुहुर्मुहुः नमस्ते क्रोधसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते वसुरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते चान्तकाय च नमस्ते यमसंज्ञाय नमस्ते सरए विभो नमस्ते मन्दसंज्ञाय शनैश्चरणमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। ततः कृताञ्जलिर्भूत्वा स्तुतिं चक्रे स्वबालकः भयेन महता युक्तस्तः समप्रयच्छ तं मुनिं। पिप्पलादो द्विजश्रेष्ठः पणिपत्ये मुहुर्मुहुः नमस्ते क्रोधसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते वसुरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते चान्तकाय च नमस्ते यमसंज्ञाय नमस्ते सरए विभो नमस्ते मन्दसंज्ञाय शनैश्चरणमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। ततः कृताञ्जलिर्भूत्वा स्तुतिं चक्रे स्वबालकः भयेन महता युक्तस्तः समप्रयच्छ तं मुनिं। पिप्पलादो द्विजश्रेष्ठः पणिपत्ये मुहुर्मुहुः नमस्ते क्रोधसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते वसुरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते चान्तकाय च नमस्ते यमसंज्ञाय नमस्ते सरए विभो नमस्ते मन्दसंज्ञाय शनैश्चरणमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। ततः कृताञ्जलिर्भूत्वा स्तुतिं चक्रे स्वबालकः भयेन महता युक्तस्तः समप्रयच्छ तं मुनिं। पिप्पलादो द्विजश्रेष्ठः पणिपत्ये मुहुर्मुहुः नमस्ते क्रोधसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते वसुरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते चान्तकाय च नमस्ते यमसंज्ञाय नमस्ते सरए विभो नमस्ते मन्दसंज्ञाय शनैश्चरणमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। ततः कृताञ्जलिर्भूत्वा स्तुतिं चक्रे स्वबालकः भयेन महता युक्तस्तः समप्रयच्छ तं मुनिं। पिप्पलादो द्विजश्रेष्ठः पणिपत्ये मुहुर्मुहुः नमस्ते क्रोधसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते वसुरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते चान्तकाय च नमस्ते यमसंज्ञाय नमस्ते सरए विभो नमस्ते मन्दसंज्ञाय शनैश्चरणमोऽस्तु ते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। ततः कृताञ्जलिर्भूत्वा स्तुतिं चक्रे स्वबालकः भयेन महता युक्तस्तः समप्रयच्छ तं मुनिं। पिप्पलादो द्विजश्रेष्ठः पणिपत्ये मुहुर्मुहुः नमस्ते क्रोधसंस्थाय पिङ्गलाय नमोऽस्तु ते नमस्ते वसुरूपाय
कृष्णाय च नमोऽस्तुते। नमस्ते रौद्रदेहाय नमस्ते चान्तकाय च नमस्ते यमसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तुते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। ततः कृताञ्जलिर्भूत्वा स्तुतिं चक्रे स्वबालकः। भयेन महता युक्तस्तः समप्रयच्छ तं मुनिं। पिप्पलादो द्विजश्रेष्ठः पणिपत्ये मुहुर्मुहुः। नमस्ते क्रोधसंस्थाय पिङ्गलाय नमोऽस्तुते। नमस्ते वसुरूपाय कृष्णाय च नमोऽस्तुते। नमस्ते रौद्रदेहाय नमस्ते चान्तकाय च नमस्ते यमसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तुते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। ततः कृताञ्जलिर्भूत्वा स्तुतिं चक्रे स्वबालकः। भयेन महता युक्तस्तः समप्रयच्छ तं मुनिं। पिप्पलादो द्विजश्रेष्ठः पणिपत्ये मुहुर्मुहुः। नमस्ते क्रोधसंस्थाय पिङ्गलाय नमोऽस्तुते। नमस्ते वसुरूपाय कृष्णाय च नमोऽस्तुते। नमस्ते रौद्रदेहाय नमस्ते चान्तकाय च नमस्ते यमसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तुते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। ततः कृताञ्जलिर्भूत्वा स्तुतिं चक्रे स्वबालकः। भयेन महता युक्तस्तः समप्रयच्छ तं मुनिं। पिप्पलादो द्विजश्रेष्ठः पणिपत्ये मुहुर्मुहुः। नमस्ते क्रोधसंस्थाय पिङ्गलाय नमोऽस्तुते। नमस्ते वसुरूपाय कृष्णाय च नमोऽस्तुते। नमस्ते रौद्रदेहाय नमस्ते चान्तकाय च नमस्ते यमसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तुते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। ततः कृताञ्जलिर्भूत्वा स्तुतिं चक्रे स्वबालकः। भयेन महता युक्तस्तः समप्रयच्छ तं मुनिं। पिप्पलादो द्विजश्रेष्ठः पणिपत्ये मुहुर्मुहुः। नमस्ते क्रोधसंस्थाय पिङ्गलाय नमोऽस्तुते। नमस्ते वसुरूपाय कृष्णाय च नमोऽस्तुते। नमस्ते रौद्रदेहाय नमस्ते चान्तकाय च नमस्ते यमसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तुते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। ततः कृताञ्जलिर्भूत्वा स्तुतिं चक्रे स्वबालकः। भयेन महता युक्तस्तः समप्रयच्छ तं मुनिं। पिप्पलादो द्विजश्रेष्ठः पणिपत्ये मुहुर्मुहुः। नमस्ते क्रोधसंस्थाय पिङ्गलाय नमोऽस्तुते। नमस्ते वसुरूपाय कृष्णाय च नमोऽस्तुते। नमस्ते रौद्रदेहाय नमस्ते चान्तकाय च नमस्ते यमसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तुते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। ततः कृताञ्जलिर्भूत्वा स्तुतिं चक्रे स्वबालकः। भयेन महता युक्तस्तः समप्रयच्छ तं मुनिं। पिप्पलादो द्विजश्रेष्ठः पणिपत्ये मुहुर्मुहुः। नमस्ते क्रोधसंस्थाय पिङ्गलाय नमोऽस्तुते। नमस्ते वसुरूपाय कृष्णाय च नमोऽस्तुते। नमस्ते रौद्रदेहाय नमस्ते चान्तकाय च नमस्ते यमसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तुते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। इति श्री शनैश्चरस्तोत्रम् श्री शनैश्चरार्पणमस्तु। ॐ शनैश्चराय नमः।